ॐ श्री परमात्मने नमः। ॐ श्री परमात्मने नमः। अथ पञ्चमोऽध्यायः। अथ पञ्चमोऽध्यायः। अथ पञ्चमोऽध्यायः। अथ पञ्चमोऽध्यायः। कर्मसन्न्यासयोगः। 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 अर्जुन उवाच। अर्जुन उवाच। अर्जुन उवाच। अर्जुन उवाच। सन्न्यासं कर्मणां कृष्ण। सन्न्यासं कर्मणां कृष्ण। सन्न्यासं कर्मणां कृष्ण। सन्न्यासं कर्मणां कृष्ण। पुनर्योगं च शंससि। पुनर्योगं च शंससि। पुनर्योगं च शंससि। पुनर्योगं च शंससि। सन्न्यासं कर्मणां कृष्ण। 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 पुनर्योगं च शंससि। यच्छ्रेययेतयोरेकम्। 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 तन्मे ब्रूहि सुनिश्चितम्। तन्मे ब्रूहि सुनिश्चितं। तन्मे ब्रूहि सुनिश्चितं। तन्मे ब्रूहि सुनिश्चितं। यच्छ्रेययेतयोरेकम्। तन्मे ब्रूहि सुनिश्चितम्। यच्छ्रेययेतयोरेकं। तन्मे ब्रूहि सुनिश्चितं। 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 सन्न्यासं कर्मणां कृष्ण। पुनर्योगं च शंससि। यच्छ्रेययेतयोरेकं। तन्मे ब्रूहि सुनिश्चितं। सन्न्यासं कर्मणां कृष्ण। पुनर्योगं च शंससि। यच्छ्रेययेतयोरेकं। तन्मे ब्रूहि सुनिश्चितम्।